ॐ मार्तण्डाय नमः ॐ त्र्यम्बकाय नमः ॐ खड्गधरा नमः ॐ महादेवाय नमः ॐ रजनीश्वराय नमः ॐ जगदीश्वराय नमः ॐ त्रिशूलहस्ताय नमः ॐ त्रिपुरारये नमः ॐ सदाशिवाय नमः ॐ जटाजूटाय नमः ॐ कैलासपतये नमः ॐ चन्दनभूषणाय नमः ॐ पार्वतीवल्लभाय नमः ॐ चन्द्रशेखराय नमः ॐ गङ्गाधराय नमः ॐ निराकाराय नमः ॐ जगन्नाथाय नमः ॐ महेश्वराय नमः ॐ महारुद्राय नमः ीररूपाय नमः ॐ भक्तवत्सलाय नमः ॐ भुजङ्गनाथाय नमः ॐ शिववरदमूर्तये नमः ॐ पञ्चाननाय नमः गिरिजापतये नमः ॐ दम्भोलीधराय पशुपतये नमः ॐ मल्लान्तकाय नमः ॐ कर्पूर गौराय नमः ॐ मणिसूदनाथाय नमः ॐ शङ्कराय नमः ॐ असुरान्तकाय नमः ॐ सर्पभूषणाय नमः सङ्ग्रामवीराय नमः ॐ असुरमर्दनाय नमः ॐ वागीश्वराय नमः ॐ ज्ञानदाताय नमः ॐ भक्तिप्रियाय नमः ॐ भैरवाय नमः ॐ शिवाय नमः ॐ भालचन्द्राय नमः ॐ मार्तण्डभैरवाय नमः भस्मोद्धाराय नमः ॐ नागेन्द्रभूषणाय नमः ॐ व्याघ्राम्बराय नमः ॐ नीलकण्ठाय नमः त्रितापहाराय नमः चन्द्रमौलये नमः ॐ भूतभव्यत्रिनयनाय नमः ॐ लोकपालाय नमः ॐ दीनवत्सलाय नमः ॐ देवेन्द्राय नमः ॐ हयवाहनाय नमः ॐ नीलग्रीवाय नमः ॐ अन्धकध्वंसये नमः ॐ शशाङ्कचिय नमः ॐ श्रीकण्ठाय नमः ॐ वासुकीभूषणाय नमः ॐ उदारधीराय नमः ॐ दुष्टमर्दनदेवेशाय नमः नितापशमनाय नमः ॐमावराय नमः ॐ चाश्वलाय नमः ॐ खड्गराजाय नमः ॐ गौरशङ्कराय नमः मृडानि वराय नमः ॐ भवमोचकाय नमः ॐ पिनाकपाणये नमः ॐ जगदुद्धाराय नमः ॐ दशवक्त्राय नमः ॐ शिवसाम्बाय नमः ॐ पञ्चदशनेत्रकमलाय नमः ॐ वीषकण्ठभूषणाय नमः ॐ शूलपाणये नमः मायाचालकाय नमः ॐ जगदीशाय नमः ॐ निर्विकाराय नमः ॐ त्रिपुरहराय नमः यार्णवाय नमः ॐ हिमनगजामाताय नमः